ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य अपत्याधिकारप्रकरणस्य 12 पाठः गतपाठः अस्माभिः पठितः। अस्मिन् पाठे आदौ तावत् सूत्रम् अस्माभिः पठितं ऋष्यन्धकवृष्णिगुरुभ्यश्च इति। तत्र ऋषिवाचकेभ्यः, अन्धकवंशवाचकेभ्यः, वृष्णिवंशवाचकेभ्यः, कुरुवंशवाचकेभ्यश्च शब्देभ्यः अपत्यार्थे अस्माभिः अणप्रत्ययः पठितः। वासिष्ठः, वैश्वामित्रः, वासुदेवः, अनिरुद्धः इत्यादीनि उदाहरणानि, तत्रैव च कानिचन प्रत्युदाहरणानि अपि दृष्टानि। ततः एतत् सूत्रपठनवेलायामेव ऋषिशब्दस्य निर्वचनम् अपि विस्तरेण व्याख्यानुसारम् अस्माभिः श्रुतं। ततः तत्र अग्रिमं सूत्रं मातृसंख्यासम्भद्रपूर्वायाः इति पठितं। तत्र संख्यादिपूर्वस्य मातृशब्दस्य उदादेशः स्यात् अणप्रत्ययश्च भवति। द्वैमातुरः, षाण्मातुरः, साम्मातुरः, भाद्रमातुरः इत्यादीनि रूपाणि साधितानि। तत्र सम्भद्रपूर्वायाः संख्यासम्भद्रपूर्वायाः इति विशेषणपदं स्त्रीलिङ्गे यत् प्रयुक्तं तत्र मातृशब्दः पुल्लिङ्गे विद्यमानस्तु न गृह्यते इति तेन धान्यमातुः ग्रहणमत्र न भवति इति। नाम यः परिमापकः वर्तते तादृशस्य ग्रहणम् अत्र न भवति, अपि तु मातृशब्दः स्त्रीलिङ्गे ऋकारान्तः वर्तते तस्य शब्दस्य एव अत्र ग्रहणं भवति इति कश्चन विशिष्टः सिद्धान्तः अस्माभिः तत्र ज्ञातः। ततः तत्र प्रत्युदाहरणचर्चा अस्माभिः वर्तते क्रियमाणा। एतावान् विशेषः अस्माभिः गतपाठे पठितः। एवञ्च 12 पाठः अयं गतपाठः आसीत्। इदानीं अपत्याधिकारप्रकरणस्यास्य 23 पाठस्य भवति तत्र आरम्भः। तत्र मातृसंख्यासम्भद्रपूर्वायाः इत्यस्मिन् एव सूत्रे अस्माभिः पठ्यते यत् प्रत्युदाहरणं तत्र पृच्छ्यते ग्रन्थकारेण यत् सङ्ख्याया इति किं, नाम सङ्ख्यापूर्वायाः इत्युच्यते खलु। सङ्ख्या इति किं, सङ्ख्यापूर्वकत्वं भवेत् मातृशब्दस्य इति खलु उच्यते। एवं तर्हि पूर्वकत्वं यत्र मातृशब्दस्य नास्ति तत्र तु उदादेशो न भवति। तदुच्यते अत्र किं, सौमात्रः इति। कथं विग्रहः? सुमातुः अपत्यम् इत्यर्थे। सुमाता च का? शोभना चैषा माता च सुमाता। कः समासः? प्रादिस्समासः। स च अस्माभिः समासप्रकरणे पठितः। एवञ्च किमुच्यते? सुमातुः अपत्यम् इत्यर्थे तस्यापत्यम् इत्यनेन सूत्रेण अणप्रत्ययो भवति इति। तर्हि का स्थितिः जायते? सुमातृ अ आदिवृद्धिः, सौमातृ अ ऋवर्णस्य स्थाने रेफः इको यणचि इत्यनेन सौमातृ अ मेलनेन सौमात्रा इति प्रयोगः भवति सिद्धः। ततः सुप्रत्ययः सस्येरुक्ते विसर्गे सति सौमात्रः इति व्यवह्रियते। एवं खलु? तत्र उच्यते संख्यासम्भद्रपूर्वत्वाभावान्नायमण्। नाम संख्यासम्भद्रपूर्वकत्वं नास्ति कस्य? सु इत्यस्य। अतः अयं
तत्पूर्वकत्वात् अण् न अपि तु सुमातृशब्दात् तस्यापत्यम् इत्यनेन एव अत्र अण् उच्यते इत्यर्थः। कथयति उत्वमपि तत्सन्नियोगशिष्टत्वात् नेति भावः नाम संख्यासम्भद्रपूर्वकत्वं यदा मातृशब्दस्य भवति तदैव मातृशब्दस्य उदन्तादेशो भवति इति खलु ह्यः अस्माभिः दृष्टम्। अन्यथा तु न भवति। अतः तत्सन्नियोगशिष्टत्वात् सः अण् अपि सः उदादेशोऽपि अत्र न भवति, परन्तु तस्यापत्यमिति सामान्येन विहित एव अण् अत्र भवति। अतः सौमात्रः इति प्रयोगः सिद्धः भवति। एवमेव दुष्टा माता यस्य यद्यपि माता दुष्टा न भवति, परन्तु अद्यत्वे अस्मिन् लोके दृश्यन्ते क्वचित्, सः दौर्मात्रः इति वक्तुं शक्यते। भवतु नाम न दौर्मात्रविषये अत्र न चर्चितम्, एवमेव उक्तम्। अथवा प्रकारान्तरेण अपि वक्तुं शक्नुमः, अन्यं शब्दमपि परिकल्प्य वक्तुं शक्नुमः उदादेशाभावम्। अग्रे उच्यते ननु द्वैमात्रेयः इति कथम्? तत्र प्रयोगः श्रूयते द्वैमात्रेयः इति। तत्र उच्यते नाम सः प्रयोगः कुतः? द्वैमातुरः इति खलु स्यात्, द्वैमात्रेयः इति कथम् अपत्यार्थे इति आक्षिप्यते। तत्रोच्यते संख्यापूर्वकतया अणः उत्वस्य च, नाम यत्र मातृशब्दात् पूर्वं संख्यावाचकः शब्दः वर्तते तत्र अण् यः वर्तते अपि च उत्वं यद्वर्तते, नाम ऋवर्णस्य स्थाने उदादेशः च यः वर्तते तस्य च दुर्वारत्वात् तस्य वारणं न कर्तुं शक्यते इत्यत आह। अतः कथयति, नाम तत्र उपायं कथयति, शुभ्रादित्वादिति। तत्र मूले उक्तं किमुक्तं पश्यन्तु, शुभ्रादित्वात् द्वैमात्रेयः, नाम शुभ्रादिगणपाठे सामर्थ्यात् द्वैमात्रेयः इति प्रयोगो भवति इत्यर्थः। अत्र सम्पादकः ग्रन्थसम्पादकः पादटिप्पण्यां लिखति किं, वैमात्रेयः इति बहुत्र पाठः, वैमात्रेयः इत्यपि पाठो दृश्यते इत्यर्थः। अतः शुभ्रादिगणे तत्र अस्य पाठस्य अन्तर्भावः क्रियते। कस्य पाठस्य, कस्य शब्दस्य, अस्य शब्दस्य अन्तर्भावः क्रियते। कस्य शब्दस्य? द्विमातृ इति ऋकारान्तस्य अन्तर्भावः क्रियते। वस्तुतः शुभ्रादिगणं वयं ढकः प्रसङ्गे पठिष्यामः, तत्र विमातृ इति शब्दः पठितः वर्तते। कदाचित् आकृतिगणत्वात् द्विमातृशब्दः तत्रापि प्रयुक्तः स्यात् प्रयोगं दृष्ट्वा इति। तेन च ढक् विधीयते। केन? शुभ्रादिभ्यश्च पठिष्यते अचिरेण एव तत्सूत्रम्। अतः कथयति शुभ्रादिभ्यश्च इति ढकिरूपम् इत्यर्थः। ढकि सति किति च इत्यनेन आदिवृद्धिः, द्वैमातृ ढ आयनेयीनीयः फडखजगां प्रत्ययादीनाम् इत्यनेन ढ स्थाने ए आदेशः, द्वैमातृ एय ऋवर्णः यः वर्तते तस्य इको यणचित्यनेन रेफः, द्वैमातृ एय मेलनेन द्वैमात्रेय सुप्रत्ययः सस्यऋत्वविसर्गे सति द्वैमात्रेयः इति प्रयोगः भवति सिद्धः इत्यर्थः। इति एतावान् विशेषः अस्मिन् गणे वर्तते, अस्मिन् सूत्रे वर्तते, मातृसङ्ख्यासम्भद्रपूर्वायाः इत्यत्र। इदानीम् अग्रिमं सूत्रम् अनुसरामः। अष्टाध्यायीक्रमे मातृसङ्ख्यासम्भद्रपूर्वायाः इत्यस्मात् अनन्तरं सूत्रं वर्तते, इहापि तदेव सूत्रं गृहीतं, कन्यायाः कनेन च इति। पदच्छेदः द्रष्टव्यः। तत्र कन्यायाः इति कन्याशब्दस्य षष्ठीविभक्तिः या वर्तते तस्याः प्रथमान्तं पदं, नाम प्रथमाविभक्तेः एकवचनान्तं पदं वर्तते कन्यायाः। अग्रे उच्यते कनीन इति।
तत्र उच्यते लुप्तप्रथमान्तनिर्देशः नाम कनीन इत्यत्र प्रथमा वर्तते नाम प्रथमान्तं तत्पदं, परन्तु छन्दोङ्गत्वात् अथवा वेदाङ्गत्वात् प्रकृते विभक्तेः लुक् आश्रितः वर्तते ऋषिणा। कनीनः इति न श्रूयते, कनीन इत्येव श्रूयते। अतः कथयति व्याख्याता अग्रे कनीन इति लुप्तप्रथमाकम्। तत्र च इति खलु पठितः अग्रे, तत्र उच्यते व्याख्याता किं कथयन्नस्ति अग्रे ढक इति। उपरि उक्तं मूले पश्यन्तु ढकोपवादः, ढकोपवादो अण् नाम स्त्रीभ्यो ढकि इति विहितस्येत्यर्थः। स्त्रीलिङ्गवाचकेभ्यः शब्देभ्यः अपत्यार्थे ढक् प्रत्ययः विहितः भवति। केन? स्त्रीभ्यो ढक् अचिरेण तत्सूत्रं पठिष्यते। अतः ढकि सति तत्र अनिष्टः प्रयोगः स्यात्, परन्तु तस्य बाधनाय अयमारम्भः कन्यायाः कनेन च इति। व्याख्याता कथयति कनीनादेशश्च इति। मूले पश्यन्तु तत्सन्नियोगेन कनीनादेशश्च इति। नाम कन्याशब्दात् अणप्रत्ययः भवति अपत्यार्थे, तत्सन्नियोगेन कन्या इति शब्दस्य स्थाने कनीन इति आदेशो भवति इत्यर्थः। कस्य आदेशो भवति चेत् तत्र व्याख्याता इतोपि स्पष्टतया कथयति प्रकृतेरिति शेषः, नाम प्रकृतेः स्थाने कनीन इत्यादेशो भवति इत्यर्थः। एवं किल? एवञ्च कन्याशब्दात् विहितः अण् अपत्यार्थे तत्र कन्याशब्दस्य स्थाने कनीन इति आदेशो भवति। तत्र उदाह्रियते किं? कानीनो व्यासः कर्णश्च इति। उदाहरणं तु साधनीयं कानीनः। तत्र कन्याशब्दात् अपत्यार्थे अण् प्रत्ययः कन्या अण्। द्वितीयञ्च कार्यं कन्या इति प्रकृतेः स्थाने कनीन इति आदेशः जायते। का स्थितिः जाता? कनीन अण्। अणः णित्वात् कनीन इत्यस्मिन् शब्दे यः आद्यः अच् तस्य वृद्धिः भवति तद्धितेष्वजामादेः इत्यनेन। कानीन अ इति स्थितिः जायते। कानीन अ इत्यवस्थायां कानीन इत्यत्र नकारात् परः विद्यमानः यः अकारः तस्य लोपः भवति। कानीन अ मेलनेन कानीन सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कानीनः इति रूपं सिद्ध्यति। कः कानीनः इति चेत् तत्र उक्तं व्यासः कानीनः, कर्णः कानीनः। तत्र ऐतिह्यं वर्तते यत् व्यासः कर्णश्च ययोः मात्रोः सकाशात् जन्म प्राप्तवन्तौ तयोः विवाहः न जातः आसीत्। कन्यावस्थायामेव व्यासः जनिं प्राप्तवान्, कन्यावस्थायामेव कर्णोऽपि जनिं प्राप्तवान्। ऐतिह्ये तत्र श्रूयते, तत्र कथयति व्याख्याता कथयति पश्यन्तु। भारते व्यासः, भारते नाम महाभारते इति, महाभारताख्ये ग्रन्थे इत्यर्थः। भारते व्यासः कर्णश्च कन्यायाः पुत्रौ इति प्रसिद्धम् इति। नाम कन्यायाः पुत्रौ तौ स्तः। तत्र यावदहं स्मरामि, यावद् ऐतिह्यं मम ज्ञानं वर्तते, काचित् सत्यवती शान्तनोः तत्र या पत्नी सञ्जाता पश्चात् तस्याः सत्यवत्याः पुत्रः व्यासः तस्याः कन्यावस्थायामेव जनिं प्राप्तवान्। एवमेव
कर्णस्तु कौन्तेयः, नाम कुन्ती या आसीत्, कुन्तिभोजस्य पुत्री या कुन्ती, तस्याः अपि विवाहात् पूर्वम् एव कर्णः जन्म प्राप्तवान्। अतः ऐतिह्ये, इतिहासे एतौ द्वौ पुरुषौ प्रसिद्धौ। अद्यत्वेपि यदि कश्चन तत्र काचित् सन्ततिः यदि विवाहात् पूर्वमेव कस्याश्चित् कन्यायाः उत्पन्नः भवति तर्हि सः कानीनः इति संस्कृतेन व्यवह्रियते। तत्रोच्यते ननु कन्यायाः अप्रादुर्भूतयौवनत्वात्, कन्यावस्था तु पूर्णतया यौवनावस्थां न प्राप्तवती भवति। तत्र यौवनम् अप्रादुर्भूतं भवति, पूर्णतया प्रादुर्भूतं न भवति। अतः तत्र उच्यते कन्यायाः अप्रादुर्भूतयौवनत्वात् पुंसंयोगाभावात्। अप्रादुर्भूतयौवनत्वं यदि, तर्हि पुंसां संयोगः न भवति। कन्यावस्थायां पुंसा संयोगो न भवति, कस्याः कन्यायाः। यतः पुंसा संयोगस्तु विवाहात् परमेव भवति, एवं किल। धार्मिकः पुंसा संयोगः यः सः। अतः पुंसंयोगाभावात् कथम् अपत्यत्वसम्बन्धः इति इत्यतः आह। तर्हि अपत्यत्वसम्बन्धः कथं नाम, अपत्यत्वं तस्य एव भवति यः तत्र पाणिग्रहणसंस्कारानन्तरं दम्पत्योः सकाशात् जन्म प्राप्तवान् भवति, तस्य अपत्यत्वं, तद् अपत्यम् इति। तर्हि कन्यायाः सकाशात् जन्म प्राप्तवान् यः, सः अपि अपत्यपदवाच्यो वा इति शङ्कायां जातायां तत्र समाधानम् उच्यते अनूढाया इति। अनूढायाः इत्यस्य कः अर्थः? अलब्धविवाहायाः इति तत्र मूले पश्यन्तु। अनूढायाः एव अपत्यम् इत्यर्थः। नाम तत्र यस्याः विवाहः न जातः वर्तते, यस्याः पाणिग्रहणसंस्कारः न जातः वर्तते, तस्याः अपत्यम् इति अर्थः अत्र अवगन्तव्यः। कस्य? कानीन इति शब्दस्य। अग्रे कथयति एतच्च भाष्ये स्पष्टं, नाम अयं सोऽयं सिद्धान्तः भाष्ये स्पष्टः वर्तते। एवं रीत्या तत्र भाष्ये प्रतिपादितं वर्तते। अतः कन्यायाः सकाशात् प्राप्तवान् यः जन्म, सोऽपि कानीनः भवितुम् अर्हति, तस्याः अपत्यभूत एव सः। किञ्च कन्यायाः यौवनं प्रादुर्भूतं न भवति इति न, परन्तु तत्र विवक्षा नाम एषा नाम विवाहात् परमेव सा पूर्णतया प्रादुर्भूतयौवना इति मन्यते। सः कश्चन धार्मिकः पन्थाः। ततः पूर्वं सा प्रादुर्भूतयौवना सञ्जाता चेदपि पाणिग्रहणसंस्कारात् पूर्वं तस्याः यौवनत्वे तत्र काचित् अपूर्णता उच्यते इति अत्र भावः अवगन्तव्यः। अतः अनूढायाः अपत्यम्, अनूढायाः अपि सन्ततिः अपत्यपदवाच्यत्वं भजते। तस्य च नामविशेषः अथवा संज्ञाविशेषः कानीनः इति उच्यते। तादृशः महाभारते कर्णः, व्यासः च प्रसिद्धः अस्ति एव इति। एतावान् विशेषः कन्यायाः कनेन च इति सूत्रगतः वर्तते। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रति प्रविशामः। अग्रिमं सूत्रं भवति एवम्। विकर्णशुङ्गच्छगलाद्वत्सभरद्वाजात्रिषु इति। तत्र पदच्छेदं सूत्रस्य पश्यामः। विकर्णशुङ्गच्छगलात् इति प्रथमं पदं वर्तते। पञ्चमी विभक्तेः एकवचनान्तं वर्तते। समाहारद्वन्द्वः अत्र वर्तते।
विकर्णश्च शुङ्गश्च छगलश्च विकर्णशुङ्गच्छगलं तस्मात् विकर्णशुङ्गच्छगलात् इति समाहारद्वन्द्वः अत्र वर्तते। वत्सभरद्वाजात्रिषु अत्र इतरेतरयोगद्वन्द्वः वर्तते। वत्सश्च भरद्वाजश्च अत्रिश्च वत्सभरद्वाजात्रयः तेषु तत्र वत्सभरद्वाजात्रिषु एवं रीत्या इतरेतरयोगद्वन्द्वः अत्र वर्तते। विवक्षया क्वचित् नाम पूर्वपदे समाहारद्वन्द्वम् उत्तरपदे च इतरेतरयोगद्वन्द्वं प्रयोक्तुं ऋषिः स्वतन्त्रः। अस्तु, नाम पूर्वस्मिन् पदे समाहारद्वन्द्वः, अपरस्मिन् पदे इतरेतरयोगद्वन्द्वः कुतः उभयत्रापि समाहारद्वन्द्वः अथवा उभयत्रापि इतरेतरयोगद्वन्द्वः आश्रयितुं शक्यः खलु इति चेत् तत्र उच्यते इति चेत् तत्र इदमेव उच्यते किं यद् मया उक्तं, नाम स्वतन्त्रस्य विषयः नियन्तुम् अशक्यत्वात् सः स्वतन्त्रः वर्तते। तत्र अण इति अनुवर्तते कुतः शिवादिभ्योऽण् तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। व्याख्याता किं कथयति तत् पश्यामः। वत्सादिशब्दैः तद्वंश्याः विवक्षिताः इति। तत्र मूले तु शेषपूर्णेन सूत्रार्थः उक्तः किम् अपत्येण, नाम अपत्यार्थे अणप्रत्ययः अत्र भवति इत्यर्थः। तत्र उच्यते किं कथयन्नस्ति तत् पश्यन्तु। वत्सादिशब्दैः तद्वंश्याः विवक्षिताः, नाम वत्सादिशब्दाः ये वर्तन्ते तैः शब्दैः तत्तद्वंश्याः विवक्षिताः वर्तन्ते, तत्तत्सम्बद्धाः वंश्याः विवक्षिताः वर्तन्ते। अर्थात् तत्र अग्रे कथयति विकर्णशुङ्गच्छगल एभ्यः अण स्यात्, नाम सूत्रार्थं कथयति। तत्र सूत्रार्थज्ञानानन्तरं कस्य कस्य शब्दस्य कः कः शब्दः तत्तद्वंश्यः वर्तते, तत्तद्वंशवाचकः अत्र प्रयुक्तः वर्तते, तदपि सोऽपि विषयः स्पष्टः भविष्यति। पश्यन्तु पुनः सूत्रार्थं। विकर्णशुङ्गच्छगल एभ्यः अण स्यात्, नाम इत्येतेभ्यः शब्देभ्यः अणप्रत्ययः भवति अपत्यार्थे। तत्र उच्यते अग्रे कथयति वत्सवंशे भरद्वाजवंशे अत्रिवंशे चापत्ये इत्यर्थः। वत्सभरद्वाजात्रिषु इत्युक्तं खलु, विकरणस्य अपत्यम् इत्यस्मिन् अर्थे विकर्णशब्दात् अणप्रत्ययः विवक्षितः। अणप्रत्ययः भवति वत्सवंश्ये अर्थे गम्यमाने अथवा वत्सवंश्ये अपत्ये गम्यमाने, नाम वत्सवंश्यः तत् अपत्यं, वत्सवंश्यं तद् अपत्यं भवेत् इत्यर्थः। एवमेव द्वितीयः शब्दः कः? शुङ्गशब्दः। द्वितीयस्थाने कस्य वंशस्य चर्चा कृता? वत्सवंश्यस्य चर्चा कृता। अतः शुङ्गशब्दात् अणप्रत्ययः अपत्यार्थकः। तत्र भरद्वाजवंश्ये गम्यमाने कथ्यते अथवा उच्यते। एवं छगलशब्दात् अणप्रत्ययः अत्रिवंश्ये विवक्षिते उच्यते। अयम् अर्थः अत्र वर्तते। एषः सूत्रार्थः वर्तते विकर्णशुङ्गच्छगलाद् वत्सभरद्वाजात्रिषु इत्यस्य सूत्रस्य। तत्र इदानीं वयम् एकमेकं शब्दं तस्मिन् अर्थे स्वीकृत्य उदाहरणानां सिद्धिं कुर्मः। अग्रे कथयति व्याख्याता इतोपि स्फुटीकुर्वन् कथयति एतेन वत्सादीनां मूलपुरुषत्वात् विकरणादीन् प्रति अपत्यत्व असम्भवः इति निरस्तम् इति। नाम केचन यदि एवं कथयन्ति, यदि किं कथयन्ति नाम वत्सादयः ये सन्ति मूलपुरुषाः,
एवं खलु वत्सवंश्याः ये वर्तन्ते तस्य वंशस्य मूलपुरुषः कः? वत्स इत्येव खलु। वत्स किं कथयति? वत्सादीनां मूलपुरुषत्वात् विकरणादीन् प्रति, नाम विकरणादयः ये वर्तन्ते त्रयः आरम्भे पठितः, विकरणशृङ्गछगलादयः, विकरणादीन् प्रति अपत्यत्व असम्भवात् इति, नाम विकरणादीन् प्रति अपत्यत्वं न भवति। वत्सवंश्याः इमे अपत्यत्वरूपाः न भवन्ति इति ये कथयन्ति तन्निरस्तं, तथा नास्ति इति। नाम वत्सवंश्याः ये वर्तन्ते ते वत्सवंश्याः विकरणादयः वत्सादीनाम् अपत्यत्वेन परिगण्यन्ते, व्यवह्रियन्ते इत्यर्थः इति स्पष्टतार्थम् अत्र पङ्क्तिः उक्ता। एवं खलु विकरणादिभ्यः वात्स्यादिषु एव ऋष्यण इति नियमार्थं सूत्रम् इति, नाम एतेपि ऋषयः एव वर्तन्ते। तर्हि ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन एव सूत्रेण प्रकृते अण भवितुम् अर्हति खलु, वा न वा? तर्हि प्रकृते तेनैव अणु कुतः न इति चेत् नियमार्थं। कः नियमः? नाम विकरणादयः ये त्रयः अत्र पठिताः तेभ्यः वात्स्यादिष्वेव अर्थेषु, नाम वत्स्यादिवंश्ये विवक्षिते एव अणप्रत्ययः भवतु इति नियमार्थम् इदं सूत्रं वर्तते इत्यर्थः। एवं खलु? मूलं गत्वा उदाहरणानि पश्यामः, प्रत्युदाहरणानि अपि चिन्तयामः। किं कथयति तत् पश्यन्तु। वैकरणः वात्स्यः, वत्सस्य अपत्यम् अथवा वत्स्यवंश्यः वैकरणः, विकरणस्य अपत्यं पुमान् वैकरणः नाम वत्सवंश्यः इत्यर्थः, अतः सः वात्स्यः इत्यपि कथ्यते। एवं खलु? अग्रे कथयति वैकरणिरन्यः, यः वात्स्यः नास्ति, नाम वत्सवंश्यः नास्ति, तत्र तु विकरणशब्दस्य अदन्तत्वात् इञप्रत्ययः सामान्येन प्रवर्तते। तत्र इयं प्रबाध्य अण न प्रवर्तते, यतः अण तु विशिष्टार्थे एव विधीयते इत्युक्तमेव। अतः तत्र वैकरणिः इत्यस्य शब्दस्य वत्सवंश्यः इति अर्थः न भवति, तद्भिन्नार्थः भवति। वत्सवंश्यार्थे तु वैकरणः इत्येव प्रयोगो भवति इत्यर्थः। अग्रे शौङ्गो भारद्वाजः इति खलु उक्तं। द्वितीयः शब्दः शृङ्गः। अर्थेषु नाम कस्मिन् अर्थे सः अपेक्षितः, कस्मिन् वंशे सः वंशार्थे अपेक्षितः सः द्वितीयः शब्दः कः? भरद्वाजः खलु। अतः शृङ्गशब्दात् अणप्रत्ययः भारद्वाजार्थे नाम भरद्वाजवंशार्थे इत्यर्थः। अतः शौङ्गः, शृङ्ग अण आदिवृद्धिः अलोपः, शौङ्ग सस्यरुत्विसर्गे सति शौङ्गः इति प्रयोगः भवति सिद्धः इत्यर्थः। अग्रे उच्यते शौङ्गिरन्यः। यदि तु भरद्वाजवंश्यस्य विवक्षा नास्ति तर्हि तु शौङ्गिः इति प्रयोगः भवति, शृङ्गस्य अपत्यं शौङ्गिः। यतः शृङ्गनामकः जनः केवलः भरद्वाजवंशे एव जातः इति नास्ति खलु अपेक्षितम्, आवश्यकं। लोके एकम् एव नाम, एका एव संज्ञा बहूनां खलु श्रूयते, परन्तु अत्र तु अण तस्य एव अपेक्षितः यः वत्सवंश्यः इति अभिप्रायः। तृतीयः शब्दः कः? छगलशब्दः। तस्मात् अणप्रत्ययः, परन्तु अत्रिवंशार्थे। अतः उच्यते अग्रे छागल आत्रेयः। छगलशब्दात् अणप्रत्ययः णित्वात् आदिवृद्धिः अलोपः, छागल सुसस्यरुत्विसर्गे सति छागलः इति प्रयोगः भवति तत्र सिद्धः। सः कः? आत्रेयः इति।
समीचीनम्। एवञ्च इमानि उदाहरणानि प्रदत्तानि। अग्रे कथयति छागलिरन्यः यः अत्रिवंश्यः नास्ति, अन्यः कश्चन छगलः, तस्मात् तु तत्र इञ अदन्तत्वात् इञ एव भवति, छागलिः इति रूपं सिद्धं भवति। अतः अयं विवेकः तत्र नितान्तं कर्तव्यः। अग्रे कथयति कञ्चन विचारं सैद्धान्तिकं। केचित्तु शृङ्गा इत्याबन्तं पठन्ति। क्व सूत्रे वस्तुतः सूत्रमस्मत् पुरतः कथं दृश्यते? विकरणशृङ्गच्छगलात् इति खलु दृश्यते। केचन अत्र कथं पठन्ति सूत्रं? विकरणशृङ्गाच्छगलात् एवं पठन्ति। शृङ्गा इति आबन्तं नाम टाबन्तं पठन्ति इत्यर्थः। तत्र उच्यते तेषां ढक् प्रत्युदाहरणं नाम ढक् प्रत्ययान्तं तेषां प्रत्युदाहरणं भवति इति। नाम शृङ्गा इति आकारान्तः पठितः यदि, तर्हि शृङ्गायाः अपत्यं तत्र शौङ्गः इत्येव कस्मिन् अर्थे विवक्षिते? भरद्वाजार्थे विवक्षिते, भरद्वाजवंश्यार्थे विवक्षिते। शौङ्गः इत्येव उदाहरणं, परन्तु प्रत्युदाहरणं शौङ्गिः न भविष्यति। कुतः? अकारान्तता नास्ति। तेषां मते तत्र आबन्तः शब्दः वर्तते शृङ्गाः इति। तर्हि तेषां मते तु तत्र स्त्रीलिङ्गत्वात् स्त्रीभ्यो ढक् इत्यनेन ढक् प्रत्ययः प्राप्तः भवति। अतः ढक् प्रत्ययान्तः अत्र शब्दः उदाहरणं भवति, अथवा ढक् प्रत्ययान्तं पदमत्र उदाहरणं भवति। अतः शृङ्गा इत्यस्मात् ढकिसति आदिवृद्धौ ए आदेशे च सति आलोपे च सति शौङ्गेयः इति प्रत्युदाहरणं भवति, न तु शौङ्गिः इति। एवं किल इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते, अस्माभिः अत्र यः पठितः। इदानीं वयम् अग्रिमं सूत्रमत्र पठामः। अग्रिमं सूत्रं भवति पीलाया वा इति। पीलायाः इति वस्तुतः पदं पञ्चमी विभक्तिः तत्र भवति, एकवचनं च भवति। ततः वा इति अव्ययपदं भवति। एवं खलु? तर्हि तत्र पीला इत्यस्मात् शब्दात् नाम आदौ तत्र किं किम् अनुवर्तते इति पश्यामः। अण् तस्यापत्यं नाम अण् इति तस्यापत्यम् इति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति यथा पूर्वम् अत्र अनुवर्तते। तत्र व्याख्याता कथयति अपत्येणिति शेषः। नाम अपत्यार्थे पीलाशब्दात् अपत्यार्थे अणप्रत्ययो भवति इति शेषः। पीला काचित् तस्याः अपत्यं। तदेव कथयति अग्रे पीला नाम काचिन्मानुषी इति। मानुषीवाचकेभ्यः शब्देभ्यः तत्र विशिष्टा व्यवस्था अस्माभिः विगतपाठे पठिता, तत्स्मर्तव्या। अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः कस्तस्य सूत्रार्थः? अवृद्धेभ्यः नदीमानुषीनामभ्यः अं स्यात् इति यामुनः नार्मदः इत्यादीनि रूपाणि अस्माभिः साधितानि, तद्बुद्धौ स्थापयन्तु। यतः तेन सूत्रेण सम्बन्धः अत्र वर्तते। किं कथयति व्याख्याता? पीला नाम काचिन्मानुषी इति। काचिन्मानुषी वर्तते, यस्याः नाम पीला वर्तते, नाम मानवसमुदाये काचित् वर्तते यस्याः नाम पीला वर्तते इत्यर्थः। अग्रे कथयति तन्नामिकाणमिति। मूलं पश्यन्तु। तन्नामिकाणं बाधित्वा द्व्यचः इति ढकि प्राप्ते पक्षे अणविधीयते इति। तन्नामिकाण् कः इति चेत् अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः यामुनः नार्मदः इत्यादीनि रूपाणि तत्र साधितानि। अतः तन्मानुषी तत्र तन्नामिक
कः यः अण् सः मया अत्र पुनः व्याख्यातव्यः इति नास्ति। भवन्तः तत्सूत्रं श्रुतवन्तः सन्ति, पठितवन्तोऽपि सन्ति। एवं खलु? तर्हि किं कथयति, मूले किं कथयति तत् पश्यन्तु। तन्नामिकाणं बाधित्वा, नाम वृद्धाभ्यो नदीमानुषिभ्यस्तन्नामिकाभ्यः इत्यनेन सूत्रेण यः अण् अत्र प्राप्तः तम् अणं प्रबाध्य अग्रे उच्यते द्व्यचः। अष्टाध्याय्याम् इदानीम् अचिरेण एव अग्रे ढकः प्रकरणे सूत्रं पठिष्यते। द्व्यचः कथं सूत्रक्रमः? पीलाया वा ढक् च मण्डूकात् स्त्रीभ्यो ढक् द्व्यचः इतश्चान्यः। एवं रीत्या तत्र द्व्यचः इति पठितं खलु। पीला इति शब्दः द्व्यच अपि वर्तते। द्वौ अचौ यस्मिन् सः द्व्यच्, तस्मात् द्व्यचः। अतः कथयति द्व्यचः इति ढकि प्राप्ते, नाम ढगपि प्राप्तः, पक्षे अण् विधीयते। नाम द्व्यचः इत्यस्मात् नित्यतया एव ढक् प्राप्तः, परन्तु पक्षे अत्र पाक्षिकः अण् विधीयते इत्यर्थः। अतः प्रकृते पीलायाः अपत्यम् इत्यस्मिन् अर्थे पैलः इति रूपमपि पैलेयः इत्यपि रूपं साधनीयं। व्याख्याता किं कथयति तत् पश्यन्तु। वा ग्रहणाभावे तु, नाम वा इत्यस्य ग्रहणं यदि न क्रियेत तर्हि तु अनेन अण, केन अण? तत्र पीलायाः इति यः अण् वर्तते, अथवा तदेव तन्नामिकः यः अण् वर्तते तेन अण नित्यमेव ढको बाधः स्यात्, नाम नित्यतया एव ढकः बाधः स्यात् इति अत्र उक्तम्। नाम पक्षे ढक् न स्यात् इति अत्र उच्यते। नाम तर्हि तन्नामिकः नाम वृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इत्यनेन सूत्रेण अपि यद्यपि अणैव विधीयते, परन्तु अत्र विशेषेण पक्षे अणपि भवतु, नाम अणपि भवतु पक्षे ढगपि भवतु, तदर्थम् अत्र अणः विधानं विकल्पेन पीलायाः वा इत्यनेन आरब्धम् इति विवेकः कर्तव्यः। अतः पीलायाः अपत्यं पैलः, पीला अण्, आदिवृद्धिः पैला भत्वात् आरोपः पैल पैल सुसस्य ऋत्विसर्गति पैलः इति प्रयोगः भवति सिद्धः। एवमेव पीला इत्यस्मात् शब्दात् ढगपि प्रत्ययो भवति पक्षे द्व्यचः इत्यनेन। अतः पीला ढक् कित्वात् आदिवृद्धिः आरोपः एयादेशः, आदौ एयादेशः ततः आरोपः पैल एय पैलेय सुप्रत्ययः सस्य ऋत्विसर्गे सति पैलेयः इति रूपं भवति सिद्धम्। अत्र इदानीं व्याख्यात्रा किञ्चन कश्चन अतिरिक्तः विचारः उच्यमानः वर्तते। यद्यपि सूत्रसम्बद्धः एव, परन्तु मूले अचर्चितः विचारः अपि कश्चन उच्यमानः वर्तते। तं पश्यामः, अवगन्तुं प्रयासं कुर्मः। किं कथयति इति चेत्, न च महाविभाषया अणः पाक्षिकत्वात् तदभावे ढक् भवत्येव इति वाच्यम्। एवं किल? महाविभाषया अणः पाक्षिकत्वात्, नाम महाविभाषा का इति अत्र वस्तुतः चिन्तनीयमस्ति। अस्माभिः पूर्वं समर्थानां प्रथमाद् वा इत्यस्य अधिकारः पठितः। तत्र वा ग्रहणं कृतं, स च वा तद् वा ग्रहणं सुदीर्घं भवति। तस्य अधिकारः क्व यावत् इति अस्माभिः पठितं। वाग्रहणं तत् कुतः कृतं तदपि ज्ञातं। नाम वाग्रहणेन पक्षे वाक्यमपि भवति इति पठितम्। उपगोः अपत्यम् औपगवः इत्यपि भवति। औपगवः इति प्रयोगस्तु भवत्येव। उपगोः अपत्यम् इति पक्षे इति वाक्यमपि भवति इत्युच्यते। एवं खलु? तर्हि समर्थानां प्रथमाद्वा इत्यत्र विद्यमान वा इत्यनेन ज्ञापिता या विभाषा, सा विभाषा अत्र व्याख्यात्रा महाविभाषया उच्यमाना अस्ति वा इत्यत्र
मम काचित् जिज्ञासा वर्तते। अतः भवद्भिः श्रोतृभिः सह अहम् एतां पङ्क्तिम् आदाय एतां जिज्ञासामत्र पुरस्कुर्वन् अस्मि, उपस्थापयन् अस्मि। किं कथयति पश्यन्तु, पङ्क्तिं ध्यानेन पश्यन्तु। वस्तुतः एतादृशी महाविभाषा अस्माभिः क्व पठिता इति चेत् समासे भवन्तः पारे मध्ये षष्ठ्या वा इत्यादि सूत्रपठनवेलायां तत्र काचित् चर्चा क्रियते महाविभाषाविषये। सा च महाविभाषा का नाम? अपपरिबहिरञ्जपः पञ्चम्या इति सूत्रात् पूर्वं तत्र विभाषा इत्युच्यते। सा च विभाषा अग्रे समासान्तं यावत् गच्छति, अतः महाविभाषा इति व्यवहारः तत्र मूलेऽपि कृतः। परन्तु सा एतावत्पर्यन्तं न च समाससम्बन्धोऽपि अत्र वर्तते, एवं किल। तर्हि सा न समाससम्बन्धं यदि पश्यामः तर्हि आन्तरिकः कश्चन सम्बन्धः अस्त्यपि, यतः उपगोः अपत्यम् इति खलु उच्यते। तत्र पक्षे समासोऽपि भवति इत्यपि उच्यते। उपग्वपत्यम् इत्यपि प्रयोगो भवति, एवं खलु। पक्षे च औपगवः इत्यपि प्रयोगः भवति। वाग्रहणात् तत्र पक्षे वाक्यमपि भवति उपगोः अपत्यम् इति। अतः समाससम्बन्धः अपि कश्चन वर्तते। परन्तु सः विषयः तु नाम समासेषु पठिता या विभाषा, तया तु समासः कर्तव्यः, समासः न कर्तव्यः, पक्षे वाक्यमपि भवति इत्येतावदेव उच्यते खलु। तस्याः तद्धितैः सह सम्बन्धः कदाचिन्न स्यात् इति मम भाति। तद्धितेषु या विभाषा आरब्धा वर्तते समर्थानां प्रथमाद्वा इत्यत्र, सा तु तद्धितप्रत्ययः भवति न भवति एतादृशं विकल्पं कुर्यात्। औपगवः इति तद्धितप्रत्यययुक्तः प्रयोगो भवति, उपगोः अपत्यम् इति पक्षे वाक्यमपि भवति इति वदेत्। अतः एषा एव महाविभाषा अत्र गृहीता स्यात्, तत्र विवक्षिता स्यात् व्याख्यात्रा इति मम भाति। तथापि वाक्यं पश्यामः, पश्यन्तु किमुक्तवान्। न च महाविभाषया अणः पाक्षिकत्वात्, पीलाया वा इत्यनेन यः पाक्षिकः अण इति उच्यमानः वर्तते, तदभावे ढक् भवत्येव इति वाच्यं। नाम पाक्षिकत्वेन अयम् अणविहितः, अतः यस्मिन् पक्षे अण न भवति तस्मिन् पक्षे ढक् भवत्येव इति न वाच्यम् इति कथयति। महाविभाषया अपवादे निषिद्धे उत्सर्गः न प्रवर्तते इति ज्ञापनात् इति। नाम महाविभाषया अपवादः यः निषेधितः, यः अपवादः निषिद्धः, तस्मिन् अपवादे निषिद्धे पुनः उत्सर्गः न प्रवर्तते इति ज्ञाप्यते इति। क्व अत्र वाग्रहणेन इति मया यावद् अवगम्यमानम् अस्ति तावत्। कुतः इति चेत् अन्यथा महाविभाषया एव विकल्पः सिद्धः आसीत् इति। परन्तु मम पुनः शङ्का का, महाविभाषया तु तद्धितप्रत्ययस्य पक्षे च तद्धितप्रत्ययान्तस्य पक्षे वाक्यस्य च विकल्पः खलु उच्यते। द्वयोः प्रत्यययोः विकल्पः कथम्? एवं किल। अतः किं कथयन्नस्ति एषः, अपवादे निषिद्धे उत्सर्गो न प्रवर्तते, तेन किं, तेन इदम् अग्रे कथयति। अन्यथा शैवः शैविः इत्यादिः स्यात् इति। एवं खलु, शिवादिभ्योऽण् इति खलु अपवादः। अत इति उत्सर्गः। तर्हि कथयति, किं कथयति, अपवादे निषिद्धे उत्सर्गः न प्रवर्तेत इति, उत्सर्गः न प्रवर्तते इति। वस्तुतः उत्सर्गः अण् एव, यतः तस्यापत्यम् इति सामान्येन अण् विहितः खलु। अदन्तत्वात् इञ विधीयते इति तस्य अपवादः। अतः उत्सर्गः यः वर्तते सः अण् न प्रवर्तेत। क्व? शिव इत्यस्मात् शब्दात्। अतः शैवः इति प्रयोगः न स्यात्, अपि तु शैविः इत्येव स्यात् इति। अतः महाविभाषया अपवादे निषिद्धे, नाम अपवादस्य निषेधः यदा क्रियते तदा उत्सर्गस्यापि प्रवृत्तिः न भवति इति।
इति ज्ञापनाय अत्र वा ग्रहणं कृतम् इति वा तत्र अभिप्रायः स्यात् व्याख्यातुः इति मम भाति। मया यत् अत्र अनुभूयमानम् अस्ति तत् सम्यग् वा न वा इति भवन्तः सुधियः श्रोतारः तत्र निश्चयेन मां वैयक्तिकरूपेण एतं विषयं बोधयन्तु इति सविनयं सम्प्रार्थये। भवतु कदाचित् अग्रे प्रसङ्गान्तरे पौर्वापर्यसम्बन्धद्वारा एषः विषयः स्फुटः स्यात् इति तत् स्थलस्य प्रतीक्षां कुर्मः। मया अस्मिन् विषये शेखरः दृष्टः, प्राचीनाः व्याख्याः प्राचीनग्रन्थाः अपि दृष्टाः। तत्र तद्धितेषु महाविभाषाव्यवहारः एतावता तु न दृष्टः, अग्रे कदाचित् चर्चेत। पुनः एतेन स्वयमपि महाविभाषाव्यवहारः एतावता न कृतः वर्तते वा इत्यस्य कृते। कदाचित् समर्थानां प्रथमाद् वा इत्यत्र विद्यमानाय एव वा इत्यस्य कृते महाविभाषा इति उच्यमानं स्यात् इति मम भाति। विशिष्टतया स्पष्टता कदाचित् अग्रिमेषु प्रकरणेषु स्यात्। भवतु नाम सूत्रगतः विषयः, सूत्रेण विकल्पः च यः उक्तः सः तु स्फुटः इति अहं भावयामि, विश्वसिमि, चिन्तयामि। एवञ्च पीलायावा इति सूत्रगतः विशेषः अपि तत्र भवति सम्पन्नः। इदानीं वयम् अग्रिमं सूत्रं पठामः। साक्षात् अग्रिमं सूत्रम् अष्टाध्याय्यामपि ढक्चमण्डूकात् इति। पदच्छेदं यदि पश्यामः, सूत्रे प्रथमं पदं वर्तते ढक्, द्वितीयं पदं वर्तते च, तृतीयं पदं वर्तते मण्डूकात् इति। तत्र ढक् इति प्रथमान्तं, च इत्यपि प्रथमान्तं, मण्डूकात् इति पञ्चम्यन्तं, च इति अव्ययम्। पीलाया वा इत्यस्मात् वा इत्यपि अनुवर्तते। अण् तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि अत्र लभ्यते। एवं किल मूले कथयति चादण् नाम चकारः यः पठितः तस्मात् अण् अपि अनुवर्तते इत्यर्थः। स च अण् गतसूत्रेण विहितः यः वैकल्पिकः अण्, पाक्षिकः अण्, अतः सः स्वकीयं पक्षमपि स्वीकृत्य अत्र आयाति इत्यर्थः। अतः त्रैरूप्यम् अत्र लप्स्यते, त्रीणि रूपाणि अत्र लप्स्यन्ते इत्यर्थः। एवं किल किं कथयति व्याख्याता तत् पश्यामः। साक्षात् उदाहरणे प्रविशति। मण्डूको नाम ऋषिः, मण्डूको नाम ऋषिः इति खलु उच्यते। तत्र अन्यदपि उक्तवान्, पक्षे इञ इति मूले तत्र कथयति पूर्वसूत्राद् वा ग्रहणानुवृत्तेः इति भावः। पूर्वसूत्राद् वा इति अनुवर्तते, अपि च इत्यस्मात् अणपि अनुवर्तते। तर्हि अणपि भविष्यति, स च विकल्पेन भविष्यति, पक्षे ढक् अपि भविष्यति, एवं खलु। अपि च पक्षे तत्र विकल्पेन तत्र इञ अपि भविष्यति इति अत्र अस्ति प्रतिपाद्यमानम्। अतः रूपाणि पश्यन्तु। माण्डूकेयः इति एतेनैव सूत्रेण केन ढक् च मण्डूकात्, ढक् प्रत्यये सति मण्डूकस्य अपत्यं पुमान् इत्यस्मिन् अर्थे ढक् प्रत्ययः सः कित् आदिवृद्धिः अलोपः, आदिवृद्धिः ए आदेशः अलोपः, माण्डूक् एय माण्डूकेय सुप्रत्ययः सस्य ऋत्विसर्गे सति माण्डूकेयः इति प्रयोगः भवति सिद्धः। समीचीनम्। अपि च तत्र पक्षे तत्र चादण् इत्यपि खलु उक्तं, तच्च विकल्पं स्वीकृत्य आगच्छति। गतसूत्रात् यः विकल्पः आगतः तत्र एकस्मिन् पक्षे अण्, अपरः यः तस्य पक्षः रिक्तः विशिष्टः तत्र इञ अपि भवति इत्यर्थः। अतः मण्डूकशब्दात् अणि सति माण्डूकः इति प्रयोगः सिद्ध्यति। ई सति माण्डूकिः
इत्यपि प्रयोगो भवति। अतः मण्डूकस्य अपत्यं पुमान् माण्डूकेयः अपि भवति, माण्डूकः अपि भवति, माण्डूकिः इत्यपि भवति इत्यर्थः इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमम् उदाहरणं पश्यामः। अग्रिमम् उदाहरणमस्ति स्त्रीभ्यो ढक् इति। तत्र स्त्रीभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तः प्रयोगः अस्ति। समीचीनं। ढक् इति प्रथमान्तः प्रयोगः वर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अत्र अनुवर्तते। समीचीनं। विंशत्युत्तरशततमं सूत्रं विंशत्युत्तरशततमं सूत्रमिदं वर्तते। इतः ढकः अनुवृत्तिः सप्तविंशत्युत्तरशततमं सूत्रं यावत् यास्यति। भवतु तद् उत्तरोत्तरं स्फुटं भविष्यत्येव। तत्र किं कथयति व्याख्याता तत् पश्यामः। स्त्रीशब्देन टाबादयः स्त्रीप्रत्ययाः चातुर्थिकाः गृह्यन्ते इति। नाम स्त्रीशब्दः अत्र यः प्रयुक्तः क्व स्त्रीभ्यो ढक् इत्यत्र स्त्रीशब्दस्य खलु पञ्चमी विभक्तिः बहुवचनं च वर्तते क्व स्त्रीभ्यः इत्यत्र। तत्र स्त्री इत्यस्मात् शब्दात् नाम तत्र स्त्री इत्यनेन शब्देन किम् अवगन्तव्यं तत्र उच्यते। स्त्रीशब्देन टाबादयः स्त्रीप्रत्ययाः विवक्षिताः। एवं खलु टाप् चाप् टाप् ङीप् ङीष् ङीन् ष्फ ऊङ् तिः इत्यादयः ये प्रत्ययाः अस्माभिः विस्तरेण तत्र पठिताः एव स्त्रीप्रत्ययप्रकरणे, ते एव अत्र स्त्रीशब्देन ग्राह्याः। ते च कीदृशाः अग्रे कथयति चातुर्थिकाः, चतुर्थे भवाः चातुर्थिकाः। चतुर्थः अत्र कः? चतुर्थाध्यायः एषः यः अस्माभिः पठ्यमानः वर्तते, यत्र तद्धितस्यापि आरम्भः वर्तते, स्त्रीप्रत्ययाः अपि यत्र उक्ताः विस्तरेण अस्माभिः स्त्रीप्रत्ययप्रकरणे पठिताः। अतः चतुर्थाध्याये भवाः इमे चातुर्थिकाः स्त्रीप्रत्ययाः अत्र गृह्यन्ते इत्युच्यते। अग्रे कथयति न त्वन्येऽपि स्त्रीवाचकाः, परन्तु अन्ये स्त्रीवाचकाः शब्दाः अत्र न गृह्यन्ते, परन्तु स्त्रीप्रत्ययाः अत्र एव अत्र स्वीक्रियन्ते। कुतः कथयति व्याख्यानात्। नाम तथा लक्ष्यानुरोधेन इत्यथ आह इत्याह स्त्रीप्रत्ययान्तेभ्यः इति मूले पश्यन्तु किमुक्तं स्त्रीप्रत्ययान्तेभ्यः ढक् स्यात्। नाम स्त्रीप्रत्ययान्ताः सन्ति ये शब्दाः तेभ्यः शब्देभ्यः ढक् प्रत्ययो भवति इत्यर्थः। उदाह्रियते किं वैनतेयः इति। तत्रोच्यते विनता नाम गरुडमाता। व्याख्यात्र उच्यते गरुडः तस्य माता विनता, तस्याः अपत्यम् इति विग्रहः अत्र उच्यते। तर्हि विनता शब्दात् स्त्रीभ्यो ढक् इत्यनेन सूत्रेण ढक् प्रत्ययः। विनता ढक् कित्वात् आदिवृद्धिः वैनता ढ ए आदेशः वैनता एय। वैनता इत्यत्र वर्तमानः यः आकारः तस्य लोपः। वैनत् एय मेलनेन वैनतेय सुप्रत्ययः सस्य ऋत्वविसर्गे सति वैनतेयः इति भवति प्रयोगः सिद्धः। समीचीनम्।
अग्रे कथयति। अन्यानि अपि उदाहरणानि अत्र सन्ति। सुपर्णायाः अपत्यं सौपर्णेयः न अत्र न सन्ति, ग्रन्थान्तरात् अहं वदन्नस्मि, वृत्तिग्रन्थात् कथयन्नस्मि। गार्ग्याः अपत्यं पुमान् गार्गेयः, वत्सायाः अपत्यं पुमान् वात्सेयः, द्रौपद्याः अपत्यं पुमान् द्रौपदेयः इति। कः? अभिमन्युः इत्यर्थः। भवतु। अग्रे कश्चन विचारः विशिष्टः कर्तव्यः वर्तते, तदर्थम् अवतरणिकाम् उपस्थापयति व्याख्याता। नैव, ततः पूर्वं तु प्रत्युदाहरणं किञ्चन वर्तते। अस्तु, प्रत्युदाहरणमादाय एव नैव, अग्रे मूले उक्तं किं, बाह्वादित्वात् सौमित्रिः, सः विषयः भिन्नः। ततः पूर्वं कानिचन प्रत्युदाहरणानि उच्यमानानि सन्ति व्याख्यात्रा, यानि मूले नोक्तानि, तथापि अस्मत् स्पष्टतायै उच्यमानानि सन्ति। किं कथयति? प्रत्ययग्रहणं किम् इति। तत्र प्रत्ययग्रहणं सूत्रे तु न, सूत्रार्थकरणसमये तत्र मूले उक्तं खलु, स्त्रीप्रत्ययान्तेभ्यः ढक् स्यात् इति। तत्र सूत्रार्थकरणसमये स्त्रीप्रत्ययानां ग्रहणं कुतः, स्त्रीशब्दाः कुतः, स्त्रीलिङ्गे विद्यमानाः शब्दाः कुतः न गृह्यन्ते इति प्रश्नः। प्रश्नस्य अयमाशयः तत् प्रतिपाद्यते। कुतः प्रत्ययग्रहणम् इति कथयति। दर्त् कश्चित् क्षत्रियः, कश्चन क्षत्रियः, तस्य नाम दर्त्, तस्यापत्यं स्त्री दर्त्। तत्र दरत् यः वर्तते, तस्य अपत्यं या वर्तते स्त्री, सापि दरदेव, दरत् इत्येव। तत् द्वयं मगधकलिङ्गसूरमसादन इति एकं सूत्रमग्रे पठिष्यते। तेन सूत्रेण अणप्रत्ययः अपत्यार्थे। तस्य अणः अतश्च इति लुक् इति, तस्य लुक् नाम तस्य अणः लुक् भवति। अतः अणः लुक् जातः यदि, तर्हि आदिवृद्ध्यादिकमपि न भवति, दर्त् इत्येव अवशिष्यते। एवं खलु। तर्हि काचित् स्त्री दर्त् कथयति, तस्याः अपत्यं दारदः। एवं खलु। दर्त् इति वर्तते, तस्याः अपत्यं कः? दारदः। कुतः? दर्त् शब्दात् अणप्रत्ययः, आदिवृद्धिः, दारत् जस्त्वात् तत्र तकारस्य दकारः याति। दारद् दारद सुप्रत्ययः सस्यरुत्ते विसर्जति, दारदः इति प्रयोगः सिद्धो भवति। एवं खलु। तत्र कथयति, अत्र दरच्छब्दस्य स्त्रीलिङ्गत्वेपि, एवं खलु, स्त्रीप्रत्ययान्तत्वाभावात् न ढक्। दरच्छब्दः स्त्रीलिङ्गे वर्तते, परन्तु स्त्रीप्रत्ययः तत्र यः कोऽपि नास्ति, अतः ढक् प्रत्ययो न भवति, अपि तु अपत्यार्थकः अणेव भवति इत्यर्थः। एवं किल। अतः अत्र तत्र अपत्यार्थे स्त्रीलिङ्गे तत्र नाम स्त्रीलिङ्गे विद्यमानात् शब्दात् अपत्यार्थे ढक् कर्तुं न शक्यते, अणेव भवति। कुतः? यतः अत्र स्त्रीप्रत्ययः नास्ति। एवं खलु। यदि तु स्त्रीभ्यो ढक् इत्यत्र स्त्रीप्रत्ययान्तेभ्यः इति अर्थः न क्रियेत, स्त्रीलिङ्गे विद्यमानेभ्यः शब्देभ्यः इति अर्थः क्रियेत, तर्हि वैनतेयः इत्यादिषु ढक् तु स्यादेव, तत् दरदशब्दादपि ढक् स्यात्, दारदेयः इति अनिष्टः प्रयोगः स्यात्। एतदर्थं लक्ष्यं दृष्ट्वा व्याख्यानात् तत्र स्त्रीभ्यो ढक् इत्यत्र स्त्रीभ्यः इत्यस्य स्त्रीप्रत्ययान्तेभ्यः इत्यर्थः क्रियते इति स्पष्टतया
अयं विषयः व्याख्यात्रा अस्माकं कृते बोधितः। एतावानेव विशेषः अद्यतनपाठे भवति। इतः अग्रे वयम् अग्रे पठिष्यामः, अग्रिमे पाठे पठिष्यामः। एवञ्च अपत्याधिकारप्रकरणस्यास्य अयं 23 पाठः समाप्तिं गतः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।